सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। पुरा भारतदेशे रणजितसिंहः नाम राजा आसीत्। सः न्यायेन धर्मेण च राज्यं परिपालयति स्म। पुत्रवत् प्रजासु स्निह्यति स्म। प्रजाः अपि राजानं स्वप्राणेभ्यः अपि अधिकं भावयन्ति स्म। कदाचित् राजा वनविहारं कर्तुम् इष्टवान्। अतः स्वमित्रस्य पुरतः आत्मनः इच्छां प्रकटितवान्। तच्छ्रुत्वा मन्त्रिणः राजानं वनविहारार्थं नेतुम् एकां लघ्वीं सेनां व्यवस्थापितवन्तः। सेनायाः दक्षिणवामपार्श्वयोः अग्रे पृष्ठतश्च भटाः स्थिताः आसन्। एवं भटैः परिवृतः राजा नक्षत्रमण्डलपरिवृतः चन्द्रः इव शोभमानः आसीत्। सपरिवारः राजा शुभे मुहूर्ते वायुविहारार्थं प्रस्थितवान्। एवं गमनसमये परिवारैः सह गच्छतः राज्ञः ललाटे कुतश्चित् आगतः कश्चन शिलाखण्डः पतितः। राज्ञः ललाटे व्रणः अभवत्, रक्तमपि आगतम्। सर्वे आश्चर्यचकिताः अभवन्। भटाः अपि आश्चर्यचकिताः सन्तः झटिति कार्ये प्रवृत्ताः अभवन्। किमर्थम् एवं सञ्जातम् इति चिन्तयतः ते कारणान्वेषणे उद्युक्ताः अभवन्। ततः किञ्चित् कालानन्तरम् एव उभौ सैनिकौ एकां वृद्धां स्त्रियं बद्ध्वा राज्ञः सम्मुखे स्थापितवन्तौ। सा वृद्धा शरीरशैथिल्येन आसन्नमरणा इव दृश्यते स्म। कम्पमाना सा, प्रभो, हतभाग्या अस्मि अहम्। दिनद्वयतः अन्नाहारस्य अभावात् बुभुक्षिता अस्मि। पुत्रः तु बुभुक्षां सोढुम् अशक्नुवन् रोदनं कुर्वन् अस्ति। अतः अहं तस्मिन् वृक्षे विद्यमानं बहुबीजफलं प्राप्तुम् एकं पाषाणं क्षिप्तवती इति राजानं सखेदम् अकथयत्। वृद्धायाः वचनं श्रुत्वा महाराजः उक्तवान्, मातः, भयं मास्तु। का कथा भवत्याः गृहस्य? धैर्येण सुस्पष्टं सर्वं कथयतु इति। तदा सा वृद्धा, महाराज, भाग्यात् वञ्चिता मन्दभाग्या अहम्। मम पुत्रः दीर्घकालतः अस्वस्थः अस्ति। धनस्य सम्पादयिता अन्यः कोऽपि नास्ति। अतः फलप्राप्त्यर्थम् अहं शिलाखण्डं क्षिप्तवती। सः शिलाखण्डः यदि वृक्षे अपतिष्यत् तर्हि अहं फलं प्राप्नुम् अशक्ष्यम्। तस्मात् फलात् मम पुत्रस्य बुभुक्षाबाधा निवारिता अभविष्यत्। किन्तु दौर्भाग्यवशात् स च शिलाखण्डः भवतः ललाटे पतितः। प्रभो, भवतः मुखस्य विकारस्य हेतुः जाता अस्मि। मन्दभाग्या अहम्। मां क्षाम्यतु महाराज, मम अपराधं क्षाम्यतु इति उक्त्वा महाराजस्य पादयोः पतितवती। तदा राजा पृष्टवान्, मातः, यदि सः शिलाखण्डः वृक्षे एव अपतिष्यत् तर्हि भवत्याः फलं प्राप्तुम् अभविष्यत्, एवं ननु इति। आं महाराज इति रुदती दुःखाश्रुपूर्णा वृद्धा उक्तवती। राजा पुनः अवदत्, इदानीं तु सः शिलाखण्डः राज्ञः मम ललाटे पतितः। राजा अहं वृक्षादपि हीनः जनः न। भवत्याः पुत्रस्य च उदरपोषणार्थं यावत् आवश्यकं तावत् आहारसामग्रीम् अहं भवत्याः गृहं प्रति प्रेषयिष्यामि। भवती सुखेन जीवतु। इदानीं निश्चिन्ततया गृहं गच्छतु इति। राज्ञः वाक्यं श्रुतवत्याः तस्याः आश्चर्यम् अभवत्। सेवकाः दिङ्मूढाः जाताः। या दण्डनीया आसीत् सा किमर्थं
पुरस्क्रियमाणा अस्ति इति ते न अवगतवन्तः। राजा स्वसेवकान् आहूय आज्ञापितवान्, वर्षं यावत् जीवनं कर्तुं यावती आहारसामग्री अपेक्ष्यते तावतीम् आहारसामग्रीं 1,000 सुवर्णनाणकानि च वृद्धायै यच्छन्तु इति। एतत् श्रुत्वा जनः कोऽयं विपर्यासः इति परस्परं वार्तालापं कृतवन्तः। प्रजानां परस्परं जल्पनं श्रुत्वा राजा, जडः एषः वृक्षः पाषाणघातं प्राप्य अपि फलं ददाति, सचेतनः अहं कथं वा दण्डयेयम्? एतस्याः बुभुक्षानिवारणं प्रजापालकस्य मम आद्यं कर्तव्यम् इति उक्त्वा मन्दहासं प्रकटितवान्। राज्ञः कर्तव्यप्रियतां ज्ञात्वा अन्ये लज्जिताः अभवन्।